श्रीगुरुभ्यो नमः। दुर्गासूक्तम्। ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः परुषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी भवातोकायतनयाय संयोः विश्वानि नो दुर्गः जातवेदः सिन्धुं ननावा दुरितातिपर्षि अग्ने अत्रिवन्मनसा घृणानोऽस्माकं बोध्यविता तनूनां पृतनाजितगं सहमानमुग्रमग्निगं हुवेम परमात्सदस्तात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि कमीढ्यो अध्वरेषु सनाश्च होता नव्यश्च सत्सि स्वां चाग्ने तनुवं पिप्रियस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोकैहमादयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात्। ओम शान्तिः शान्तिः शान्तिः। दुर्गासूक्तं सम्पूर्णं शुभम्।